इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। केन्द्रे एनडीए प्रशासनस्य 11 वर्षपूर्तौ प्रधानमन्त्रिणा मोदिना सबलं प्रोक्तं यत् सबका साथ सबका विकास सबका विश्वास सबका प्रयास इत्येतादृशैः मार्गदर्शकसिद्धान्तैः केन्द्रेण पथप्रदर्शक परिष्काराः विहिताः। केन्द्रीयमन्त्रिणा जेपी नड्डा इत्यमुना प्रोदीरितं यत् प्रधानमन्त्रिणः नेतृत्वे सर्वकारेण प्रदर्शनाधारित राजनीतिं संस्थाप्य देशस्य राजनैतिक संस्कृतिः परिवर्तिता। वाणिज्योद्योगमन्त्री पीयूष गोयलः अद्य आर्थिकव्यापारसहभागितां सुदृढीकर्तुं स्विट्जरलैंड स्वीडेन देशयोः यात्राम् आरब्धवान्। भारत ऋतुविज्ञानविभागेन जम्मूकश्मीरं समेत्य उत्तरभारतस्य विभिन्नेषु स्थलेषु लू इति तापतरङ्गस्य स्थितेः सम्भावना प्रकटीकृता। अपि च अमेरिकायां व्याप्तस्य आप्रवासनाभियानस्य विरुद्धं नवीनतमप्रदर्शनेषु लॉस एंजलिस नगरस्य मध्यभागे सहस्राधिकाः आन्दोलनकारिणः नेशनल गार्ड्स इति राष्ट्रियरक्षकसैनिकैः सह संघर्षं कृतवन्तः। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् देशेन विगतेषु 11 वर्षेषु विभिन्नक्षेत्रेषु तीव्रपरिवर्तनम् अवलोकितम्। सहैव एतच्चत्वारिंशदधिकैकशत भारतीयानां सामूहिकप्रयासस्य प्रतिफलमस्ति। केन्द्रे एनडीए प्रशासनस्य 11 वर्षपूर्तौ प्रधानमन्त्रिणा मोदिना सबलं प्रोक्तं यत् सबका साथ सबका विकास सबका विश्वास सबका प्रयास इत्येतादृशैः मार्गदर्शकसिद्धान्तैः केन्द्रेण पथप्रदर्शक परिष्काराः विहिताः। सामाजिकान्तर्जालीय सन्देशे श्रीमोदिना कथितं यत् केन्द्रेण आर्थिकविकासादारभ्य सामाजिकोत्थानं यावत् जनकेन्द्रित सर्वांगीण प्रगतये ध्यानमाकर्षितम्। प्रधानमन्त्रिणा प्रोक्तं यत् अद्य देशः न केवलं प्रमुखार्थव्यवस्था वर्तते अपितु जलवायुकार्याचरणे प्राविधिक नवाचारे महत्वपूर्ण प्रकरणेषु च वैश्विकस्तरे विशिष्टस्थानमावहति। प्रधानमन्त्रिणा नमो ऐप इति तन्त्रांशे उपलब्धचलच्चित्राणां लेखानां विभिन्नाकर्षक प्रारूपाणां माध्यमेन भारतविकासयात्रायाः अवगमनार्थं जनाः आमन्त्रिताः। मञ्चेऽस्मिन् आकाशवाणी महत्वपूर्णक्षेत्रेषु सर्वकारस्य प्रयासान् प्रकाशयति। केन्द्रीयमन्त्रिणा भाजपाध्यक्षेण जेपी नड्डा इत्यमुना प्रोदीरितं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे सर्वकारेण प्रदर्शनाधारित राजनीतिं संस्थाप्य उत्तरदायित्वपूर्णं कर्तव्यपरायण सर्वकारं प्रदाय देशस्य राजनैतिक संस्कृतिः परिवर्तिता। मोदी सर्वकारस्य 11 वर्षपूर्त्यवसरे नवदिल्ल्यां वार्ताहरान् सम्बोधयन् श्रीनड्डा इत्येषः कथितवान् यत् सर्वकारेण देशस्य राजनैतिक परिदृश्यं परिवर्त्य नूतनोपक्रमः सञ्चालितः। श्रीनड्डा इत्येषः एनडीए सर्वकारस्य साहसिक निर्णयक्षमतां प्राशंसयत्। प्रधानमंत्री मोदी जी के नेतृत्व में हम 11 साल पूरे कर रहे हैं। जो विकसित भारत और विकसित भारत में अमृत काल के लिए जो सेवा सुशासन और गरीब कल्याण, इस पे जो समर्पित 11 साल प्रधानमंत्री मोदी जी के नेतृत्व में कार्य हुआ है, इट शुड बी रिटन इन गोल्डन वर्ड्स। श्रीनड्डा वर्येण आरोपितं यत् 14-2000 वर्षात् प्राक् प्रशासनानि भ्रष्टाचारलिप्तानि आसन्। सहैव सर्वत्र नकारात्मकतायाः वातावरणम् आसीत्। गवर्नमेंट बिफोर 2014 was full of corruption। एक नेगेटिविज्म का वातावरण था, कुछ नहीं बदलने वाला। लेकिन 2014 के बाद हमने ऑप्टिमिज्म देखा है। The shift, when I talk about political culture, I talk about the shift from negativism to positivism। भाजपाध्यक्षेण कथितं यत् नरेन्द्र मोदी सर्वकारेण सबका साथ सबका विकास सबका विश्वास और सबका प्रयास इत्येतत् सिद्धान्तमाश्रित्य कार्यं कृतम्। विगते एकस्मिन् दशके सर्वकारेण समाजस्य विविधवर्गेभ्यः कार्यं कृतं। सहैव सर्वकारेण महिला नेतृत्वयुतस्य विकासदृष्टिकोणस्य समेधनार्थं बलं प्रदत्तम्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाष्यतन्त्रांशे अपि समुपलब्धो भविष्यति।
वाणिज्योद्योगमन्त्री पीयूषगोयलः अद्य आर्थिकव्यापारसहभागितां सुदृढीकर्तुं स्विट्जरलैण्ड स्वीडेन देशयोः यात्राम् आरब्धवान्। सः द्विपक्षीयव्यापारं निवेशं च वर्धयितुं स्विट्जरलैण्ड देशे वैश्विकमुख्यकार्यकारिपदाधिकारिभिः उद्योगनेतृभिः सह मिलिष्यति। मन्त्री स्वीडन देशे आर्थिक औद्योगिक वैज्ञानिक सहकार्यस्य भारत स्वीडिश संयुक्तायोगस्य 21तमसत्रस्य सहाध्यक्षतां करिष्यति। एषा यात्रा प्रमुख यूरोपीय राष्ट्रैः सह सामरिकार्थिक सहभागिताम् इतोपि सुदृढीकर्तुं सुदृढव्यापारनिवेशसम्बन्धं च प्रवर्तयितुं वैश्विकवृद्ध्यै सह दृष्टेः समर्थनं कर्तुं च भारतस्य दृढप्रतिबद्धतां रेखाङ्कयति। भारतीयान्तरिक्षयात्री भारतीयवायुसेनायाः समूहनायकः शुभांशुशुक्लः श्वः एक्सियोम् चतुर्थाभियानान्तर्गतं स्वीय प्रथमायै अन्तरिक्षयात्रायै पूर्णतया सुसन्नद्धो वर्तते। सः सप्ताहद्वयं यावत् अन्ताराष्ट्रियान्तरिक्षस्थानके स्थास्यति। अमेरिकायाः फ्लोरिडायां नासायाः केनेडी केन्द्रात् श्वः भारतीयमानकसमयानुसारं सायं 2:50 सह अन्तरिक्षावरोहणं विधास्यति। आकाशवाण्या सह विशेष साक्षात्कारे भारतस्य प्रथमान्तरिक्षयात्रिणा राकेश शर्मणा शुभांशुशुक्लाय आगामिने अन्तरिक्षाभियानाय शुभकामनाः प्रदत्ताः। तेनोदीरितं यत् सः अग्रिमयात्रायै उत्सुकोऽस्ति। सहैव तेन भारतस्य अन्तरिक्षाभियानानाम् उज्ज्वलभविष्यमालक्ष्य विश्वासोऽपि प्रकटीकृतः। I'm looking forward to Sudhanshu's flight as well, just like everybody else in India. And I'm hoping that India will be the modern leader in the years to come to this world. And if we succeed in our mission, which I am quite confident we will. भारतस्य ऋतुविज्ञानविभागेन हरियाणा, चण्डीगढ़, दिल्ली, जम्मूकश्मीर, लद्दाख, पंजाब, राजस्थान, उत्तरप्रदेशेषु च जून मासस्य 11 दिनाङ्कपर्यन्तं लू इति तापतरङ्गस्य स्थितेः सम्भावना प्रकटितास्ति। विभागेनोक्तं यत् पश्चिमबङ्गे, ओडिशायां, तमिलनाडुराज्ये, पुडुचेरीराज्ये, बिहारे च अद्य उष्णार्द्रस्थितिः भवितुमर्हति। आगामिषु 3 दिवसेषु वायव्यमध्यभारतयोः अधिकतमं तापमानं 2 समेध्य 3 डिग्री सेल्सियस् मितं भवितुमर्हति। तथा च देशस्य अन्येषु भागेषु तापमाने महत्त्वपूर्णपरिवर्तनं नावलोक्यते। विभागेन हरियाणा, दिल्ली, पंजाब, पश्चिम राजस्थान, पश्चिमोत्तरप्रदेशयोः च एकान्तस्थानेषु धूलीपूर्णवायोः सम्भावना प्रकटीकृता। इस्राएल सैन्यबलेन अद्य जलवायुकार्यकर्ता ग्रेटा थनबर्ग एवं अन्ताराष्ट्रियकार्यकर्तारः यात्रिणश्च निगडिताः। इमे सर्वेपि जलपोतमाश्रित्य गजायां सहायताप्रदानाय निर्गताः। फ्रीडम फ्लोटिला गठबन्धनेन गजायां मानवीयसहायतायै इदमभियानम् आयोजितम् आसीत्। कैलिफोर्नियायां व्याप्तस्य आप्रवासन अभियानस्य विरुद्धं नवीनतमप्रदर्शनेषु लॉस एञ्जलिस नगरस्य मध्यभागे सहस्राधिकाः आन्दोलनकारिणः नेशनल गार्ड्स इति राष्ट्रियरक्षकसैनिकैः सह संघर्षं कृतवन्तः। आप्रवासन सीमाशुल्कप्रवर्तनसंस्थायाः प्रतिनिधिभिः सह राष्ट्रियरक्षकसैनिकाः जनसमूहं विकीर्णं कर्तुं बहुवारम् अश्रुधूम ग्रेनेड इत्येतयोः प्रहारं कृतवन्तः। अस्मिन् संघर्षे केचन आन्दोलनकारिणः पत्रकाराश्च व्रणिताः अभवन्। अमेरिकी राष्ट्रपतिः डोनाल्ड ट्रम्पः गृहसुरक्षासचिवं, रक्षासचिवं च व्यवस्थां पुनः स्थापयितुं सर्वाणि आवश्यकानि कार्याणि कर्तुं निर्देशं प्रदत्तवान्। अद्य रात्रौ 9:30 अस्माकं द्विभाषिक लाइव फोन इन पब्लिक स्पीक इत्येतस्मिन् कार्यक्रमे वयं योगायुर्वेदविशेषज्ञाभ्याम् अनिता कौशिक कमलकिशोराभ्यां सह शारीरिक मानसिक कल्याणाय योगस्य विषये अन्वेषणात्मकं चर्चाम् आनेष्यामः। कार्यक्रमेऽस्मिन् श्रोतारः अस्माकं विशेषज्ञाभ्यां प्रश्नान् प्रष्टुं शक्ष्यन्ति। सहैव योगस्य अभ्यासः कथं करणीयः तस्य विषये अपि ज्ञातुं शक्ष्यन्ति इति वार्ताः।